नमो नमः। परिचयपुस्तके किं किं पठितम् इत्यस्य पुनस्मारणं कुर्मः। तत्र परिचयपुस्तके सप्तमपाठे कर्मवाच्ये लङ्लकारः कथं भवति इति दर्शितम् अस्ति। तत्र कर्तृपदस्य तृतीया, कर्मपदस्य प्रथमा तथा क्रियापदे धातुः अस्ति, तस्य अग्रे य प्रत्ययः भवति। अनन्तरम् आत्मनेपदस्य लङ्लकारस्य प्रत्ययः योजितः भवति। तेन वाक्यं कथं भवति? छात्रेण पुस्तकम् अपठ्यत। एवं कर्मवाच्ये लङ्लकारः भवति। एतस्य वाक्यस्य अर्थः तथा छात्रेण पुस्तकं पठितम् इति वाक्यस्य अर्थः समानः, यतः क्त प्रत्ययः अपि भूतकालं दर्शयति। पुनः क्त प्रत्ययस्य योजना अपि कर्मवाच्ये भवति। अतः छात्रेण पुस्तकम् अपठ्यत, छात्रेण पुस्तकं पठितम् इति वाक्यद्वयं समानार्थकं वाक्यम्। पुनः लङ्लकारस्य कर्मवाच्ये तालिका भवितुमर्हति। यथा रामेण ग्रन्थः अपठ्यत। एकः ग्रन्थः अस्ति, कर्म एकवचने अस्ति, अतः अपठ्यत इति एकवचनम्। यदि ग्रन्थौ अत्र द्विवचनं तर्हि रामेण ग्रन्थौ अपठ्येताम्। पुनः यदि बहुवचनं रामेण ग्रन्थाः अपठ्यन्त। पुनः पुस्तकम् अस्ति, यः वाक्यं वदति सः पुस्तकम् उद्दिश्य वदति। देवेन त्वम् अपठ्यथाः, देवेन युवाम् अपठ्येथाम्, देवेन यूयम् अपठ्यध्वम्। इदानीं पुस्तकं स्वयं वदति। देवेन अहम् अपठ्ये, देवेन आवाम् अपठ्यामहि, देवेन वयम् अपठ्यामहि। एवं वाक्यानि भवितुम् अर्हन्ति। यथा कर्मवाच्ये लङ्लकारः परस्मैपदी धातूनां भवति, तथा एव आत्मनेपदी धातूनाम् अपि भवति। अत्र अस्ति बालकेन देशः अवन्द्यत, बालकेन देशौ अवन्द्येताम्, बालकेन देशाः अवद्यन्त, अवन्द्यन्त क्षम्यताम्। पुनः अत्र मूर्तिः अस्ति, देवस्य मूर्तिः अस्ति। देवम् उद्दिश्य भक्तः वदति अस्माभिः त्वम् अवन्द्यथाः, अस्माभिः युवाम् अवन्द्येथाम्, अस्माभिः यूयम् अवन्द्यध्वम्। पुनः देवः स्वयं वदति, स्वस्य विषये देवः स्वयं वदति युवाभ्याम् अहम् अवन्द्ये, युवाभ्याम् आवाम् अवन्द्यावहि, युवाभ्याम् वयम् अवन्द्यामहि। एवं कर्मवाच्ये लङ्लकारः भवितुमर्हति। कर्मवाच्ये क्त प्रत्ययस्य अपि योजना भवति, तस्यापि तालिका अत्र भवितुम् अर्हति। अत्र क्त प्रत्ययस्य योजना अस्ति, कृदन्तविशेषणम् अस्ति, अतः कर्मस्य लिङ्गं वचनं विभक्तिः च यथा अस्ति तथा क्त प्रत्यय कृदन्तस्य भवति। अतः ग्रन्थः पठितः, ग्रन्थौ पठितौ, ग्रन्थाः पठिताः, कविता पठिता, कविते पठिते, कविताः पठिताः, पुस्तकं पठितं, पुस्तके पठिते, पुस्तकानि पठितानि। अत्र कर्तृपदस्य तृतीया अस्ति। किमपि कर्तृपदम् अस्तु तस्य तृतीया विभक्तिः एव भवति। अधुना अत्र वाक्यद्वयस्य समानता। रामेण ग्रन्थः अपठ्यत इति वाक्यं रामेण ग्रन्थः पठितः इति वाक्यं च वाक्यद्वयं
समानार्थकम् एवम् अत्र तालिका भवितुमर्हति यत्र वाक्यद्वयं समानम् एकस्मिन् वाक्ये कर्मवाच्ये लङ्लकारस्य उपयोगः अस्ति द्वितीयवाक्ये कर्मवाच्ये क्त प्रत्ययान्त कृदन्तस्य योजना अस्ति एवं वाक्यानि तालिका च भवितुम् अर्हति। कर्तरि प्रयोगे किं भवति? कर्तृवाच्य प्रयोगे वयं जानीमः, वयं तालिकां दृष्टवत्यः। छात्रः पुस्तकम् अपठत् इति वाक्यं भवति, तत्र लङ् लकारे सः एव अर्थः छात्रः पुस्तकं पठितवान्। तव तु प्रत्ययस्य योजना कर्तरि प्रयोगे भवति, कर्तृवाच्ये भवति। अतः छात्रः पुस्तकम् अपठत्, छात्रः पुस्तकं पठितवान् इति वाक्यद्वयं समानार्थकम् अस्ति। तव तु प्रत्ययानाम् अपि वयं तालिकां दृष्टवत्यः यत्र तव तु प्रत्ययान्तं कृदन्तं विशेषणम् अस्ति। अतः तत्र विशेष्यस्य कर्तृपदस्य लिङ्गं वचनं विभक्तिः च एतेषाम् अनुसारं कृदन्तस्य अपि लिङ्गं वचनं विभक्तिः च भवति। एवं वाक्यानि वयं पठितवत्यः। तथा लङ् लकारस्य तालिकाम् अपि वयं पठितवत्यः। अधुना एकत्र बालकः पठत् इति वाक्यं बालकः पठितवान् इति वाक्यं च समानम्। बालिका पठत्, बालिका पठितवती। मित्रम् अपठत्, मित्रं पठितवत् इति वाक्यं समानम्। पुनः अत्र मध्यमपुरुषस्य तथा उत्तमपुरुषस्य प्रयोगः लङ् लकारे यदा भवति तदा यः वक्ता अस्ति, यः वा श्रोता अस्ति, यम् उद्दिश्य वाक्यमस्ति तस्य लिङ्गानुसारं कृदन्तस्य लिङ्गं भवति। कः अर्थः? यदा अहं मम विषये वदामि तदा अहं वदामि अहं पठितवती। अहं महिला अस्मि, अहं वदामि अहं पठितवती, अहं खादितवती, अहं गतवती, अहं लिखितवती। किन्तु यदा पुरुषः स्वस्य विषये वदति सः वदति अहं पठितवान्, अहं गतवान्, अहं खादितवान्। एवं यदा अहं महिलायाः विषये ताम् उद्दिश्य अहं तया सह वदामि, ताम् उद्दिश्य वदामि, महिला अस्ति, अहं वदामि त्वं पठितवती। छात्रः अस्ति, बालकः अस्ति, तम् उद्दिश्य अहं वदामि त्वं पठितवान्। एवम् अत्र वाक्यानि भवन्ति। परिचयपुस्तके अष्टमपाठे अग्रिमः बिन्दुः अस्ति। अत्र अस्ति कर्मवाच्ये लोट् लकारः। अधुना कर्मवाच्ये कर्तृपदस्य तृतीया, कर्मपदस्य प्रथमा इति वयं जानीमः। क्रियापदे धातुः अस्ति, तस्य अग्रे य इति प्रत्ययः भवति। अनन्तरम् आत्मनेपदस्य लोट् लकारस्य प्रत्ययः आत्मनेपदस्य एव केवलं भवति कर्मवाच्ये। अतः वाक्यं भवति छात्रेण पुस्तकं पठ्यताम्। परस्मैपदी धातुः अस्ति, आत्मनेपदी धातुः अस्ति चेत् बालकेन देशः वन्द्यताम्। एवं कर्मवाच्ये लोट् लकारः दर्शितः अस्ति। तर्हि अस्य तालिका भवितुमर्हति खलु? तेन वाक्यानि भवन्ति रामेण ग्रन्थः पठ्यताम्, ग्रन्थौ पठ्येताम्, ग्रन्थाः पठ्यन्ताम्। इदानीं तत्र
भगवद्गीता इति पुस्तकमस्ति। पुस्तकम् उद्दिश्य अहं वदामि, देवेन त्वं पठ्यस्व, युवां पठ्येथां, यूयं पठ्यध्वम्। इदानीं पुस्तकं स्वयं स्वस्य विषये वदति, देवेन अहं पठ्यै, आवां पठ्यावहै, वयं पठ्यामहै। एवं वाक्यानि भवितुम् अर्हति। यथा पठ इति परस्मैपदी धातुः अस्ति, तथा वन्द इति आत्मनेपदी धातोः अपि रूपाणि अत्र लिखितानि। तेन आत्मनेपदस्य अपि लोट्लकारस्य कर्मणि प्रयोगे तालिका भवितुम् अर्हति। रामेण भवान् वन्द्यताम्, भवन्तौ वन्द्येताम्, भवन्तः वन्द्यन्ताम्। इदानीं तत्र मूर्तिः अस्ति। अहं मूर्तिम् उद्दिश्य वदामि, देवेन त्वं वन्द्यस्व, युवां वन्द्येथां, यूयं वन्द्यध्वम्। पुनः तत्र देवः स्वयं वदति, ईश्वरः वा अस्ति, सः स्वयं स्वस्य विषये वदति, अहं वन्द्यै, देवेन अहं वन्द्यै, आवां वन्द्यावहै, वयं वन्द्यामहे। एवं आत्मनेपदस्यापि लोट्लकारे तालिका भवितुम् अर्हति। लोट्लकारः कर्तृवाच्ये कथं भवति इति तालिकां वयं दृष्टवत्यः। सा तालिका अस्माभिः पठिता। यत्र छात्रः पुस्तकं पठतु, परस्मैपदस्य क्रियापदं, बालकः देशं वन्दताम्, आत्मनेपदस्य क्रियापदं। पुनः तालिकाम् अपि वयं कर्तृवाच्ये लोट्लकारस्य तालिका एषा अस्ति। वाक्यानि वयं पठितवत्यः। अनन्तरम् अत्र आत्मनेपदस्य लोट्लकारस्य तालिका अस्ति। एवं पुनः स्मरणं कृतम्। अनन्तरं परिचयपुस्तके नवमपाठे इदानीम् अत्र कर्मवाच्यप्रयोगे तव्यत् अनियर् प्रत्ययस्य कृदन्तं कृदन्तानां योजना। त्वया श्लोकः पठितव्यः, त्वया गीता पठनीया, छात्रेण पद्यं पठितव्यम्। एवं कर्मवाच्ये वाक्यानि भवन्ति। तस्य तालिकाम् अपि वयं दृष्टवत्यः। अत्र पुनः स्मरणार्थं पुनः दर्शिता एषा तालिका। विधिलिङ्गलकारस्य तालिकाम् अपि वयं दृष्टवत्यः। यत्र छात्रः पुस्तकं पठेत्, छात्रः पुस्तकम् ईहेत, एवं वाक्यानि भवन्ति। परस्मैपदी क्रियापदम्, आत्मनेपदी च क्रियापदम्। एवं विधिलिङ्गलकारस्य परस्मैपदी क्रियापदस्य तालिका अत्र अस्ति। एतस्य वाचनम् एकवारं कृतम् अस्माभिः। इदानीम् अत्र वाक्यद्वयं समानार्थकम्, किन्तु प्रयोगः भिन्नः, वाक्यरचना भिन्ना। कथं? बालकः पुस्तकानि पठेत् इति कर्तृवाच्ये विधिलिङ्गलकारः, किन्तु बालकेन पुस्तकानि पठितव्यानि इति वाक्यं कर्मवाच्ये अस्ति। तत्र तव्यत् अनियर् प्रत्ययान्त कृदन्तस्य उपयोगः अस्ति। एवं कर्मवाच्ये कृदन्तस्य उपयोगः भवितुमर्हति इति अत्र दर्शितम्। वाक्यद्वयं समानार्थकं, किन्तु अत्र रचनाभेदः, वाक्यरचनाभेदः। बालकः पुस्तकानि पठेत् इति कर्तृवाच्यवाक्यं, बालकेन पुस्तकानि पठितव्यानि इति कर्मवाच्यवाक्यम्। अहं कवितां पठेयम् इति कर्तरीप्रयोगः, मया कविता पठितव्या इति कर्मणि प्रयोगः। वाक्यस्य अर्थः समानः, किन्तु प्रयोगः भिन्नः। पुनः आत्मनेपदस्य अपि
विधिलिङ् लकारस्य तालिका अस्माभिः पठिता। बालकः वन्देत। तत्रापि तव्यत् अन्यर् प्रत्ययान्तस्य उपयोगं कृत्वा प्रयोगपरिवर्तनं शक्यते। बालकः देशान् वन्देत इति कर्तृवाच्ये कर्तरिप्रयोगे वाक्यमस्ति। कर्मवाच्ये बालकेन देशाः वन्दनीयाः इति वाक्यं। तव्यत् अन्यर् प्रत्ययान्तं कृदन्तमस्ति, कर्मवाच्ये अस्ति, अर्थः समानः किन्तु रचना भिन्ना इति अस्मिन् पाठे दर्शितम् अस्ति। पुनः दशमपाठे नूतनः बिन्दुः। अधुना कर्तृवाच्यम् इति किं वयं जानीमः, कर्मवाच्यम् इति किं वयं जानीमः, किन्तु कानिचन क्रियापदानि सन्ति यत्र कर्म नास्ति, कर्मपदं नास्ति। यथा धावति, उपविशति, उत्तिष्ठति, अत्र रोदिति, हसति, अत्र कर्म नास्ति, अकर्मक क्रियापदानि सन्ति। तर्हि अकर्मक क्रियापदानां रचना कर्तृवाच्ये भवति। बालकः धावति, लेखिका उपविशति, विदूषकः हसति, वयं जानीमः। किन्तु यदि एषा रचना परिवर्त्यते, तथा यथा कर्मवाच्ये अस्ति तथा धातुः तस्य अग्रे य इति प्रत्ययः आत्मनेपदस्य केवलं प्रथमपुरुष एकवचनस्य प्रत्ययः योजितः भवति। तत्र प्रत्ययपरिवर्तनं न भवति। किमर्थं? कर्म नास्ति, कर्मवाच्ये कर्मानुसारं क्रियापदं भवति, किन्तु अत्र कर्म एव नास्ति। तर्हि क्रियापदं कस्य अनुसरणं करिष्यति? तत्र कोऽपि नास्ति। अतः क्रियापदस्य आत्मनेपदस्य केवलं प्रथमपुरुषस्य एकवचनं भवति। अतः एतस्य प्रयोगस्य नाम भावे प्रयोगः, भाववाच्यः इति अस्य नाम। अतः अत्र कर्ता यः कः अपि अस्तु तस्य तृतीया विभक्तिः भवति। अत्र कर्म नास्ति एव, अतः विभक्ति इति प्रश्नः एव न भवति। तर्हि कर्तृपदस्य तृतीया, क्रियापदस्य धातुः अधिकं य अधिकम् आत्मनेपदस्य प्रथमपुरुषे एकवचनम् इति एव नियमः। भावे प्रयोगः, भाववाच्यम् एव। छात्रेण धाव्यते, परस्मैपदी क्रियापदमस्ति, तदा एवं भवति। छात्रेण हस्यते, एवं छात्रेण उपविश्यते, एवं भवति। पुनः आत्मनेपदी क्रियापदमस्ति, वृक्षेण कम्प्यते, बालिकया लज्जते, एवं क्रियापदानि भवन्ति। इदानीं पश्यन्तु, यथा कर्मवाच्यं लट् लकारे, लङ् लकारे, लोट् लकारे भवितुमर्हति, तथा भाववाच्यमपि लट् लकारे, लङ् लकारे, पुनः लोट् लकारे भवितुम् अर्हति। वाक्यानि भवन्ति। एवं मित्रेण अधाव्यत इति वाक्यं यत्र भाववाच्यमस्ति पुनः लङ् लकारः अस्ति, एवं वाक्यानि भवन्ति। अनन्तरं वयं कर्मवाच्ये लट् लकारस्य योजना भवति, कर्मवाच्ये लङ् लकारस्य योजना भवति, लोट् लकारस्य अपि भवति इति सर्वं वयं दृष्टवत्यः। किन्तु विधिलिङ् लकारस्य अपि कर्मवाच्ये योजना भवितुम् अर्हति।
एतस्य उल्लेखः अत्र करणीयः। अतः अहम् एतत् दर्शयामि यत् छात्रः पुस्तकं पठेत् इति विधिलिङ्गकारः, छात्रः पुस्तकम् ईहेत आत्मनेपदी क्रियापदम्, पुनः तालिकां वयं पठितवत्यः, सः बालकः पठेत् इति परस्मैपदस्य तालिका, एषः बालकः वन्देत आत्मनेपदस्य तालिका, एतत् सर्वं दृष्टं। कर्मवाच्ये कर्मवाच्ये तव्यत् अन्यर् प्रत्ययानाम् उपयोगः भवति इति दृष्टम्। पुनः तस्य तालिका अपि पठिता, किन्तु पुनः अत्र परिवर्तनम् अपि दृष्टम्। किं परिवर्तनं दृष्टम्? विधिलिङ्गलकारे कर्तृवाच्यं वाक्यं बालकः पुस्तकानि पठेत्, तस्य कर्मवाच्यं करणीयं चेत् तव्यत् अन्यर् प्रत्ययानां योजना भवति। बालकेन पुस्तकानि पठितव्यानि इति कर्मवाच्यं वाक्यम् इति वयं पठितवत्यः। आत्मनेपदस्य अपि तथैव परिवर्तनं, किन्तु विधिलिङ्गलकारस्यापि कर्मवाच्यं क्रियापदं भवितुम् अर्हति। कथम्? अत्रापि धातुः अस्ति, तस्य अग्रे य भवति, आत्मनेपदस्य विधिलिङ्गलकारस्य प्रत्ययः योजितः भवति। यथा कर्म अस्ति, कर्मस्य पुरुषः वचनं च यथा अस्ति तथा विधिलिङ्गलकारस्य आत्मनेपदस्य प्रत्ययः योजितः भवति। छात्रेण पुस्तकं पठ्येत, छात्रया देशः वन्द्येत। अधुना एतद् वाक्यं छात्रेण पुस्तकं पठ्येत, छात्रेण पुस्तकं पठनीयम्, समानं वाक्यं, समाना रचना, समानार्थकं वाक्यं, कर्मवाच्यं। छात्रेण पुस्तकं पठ्येत, अत्र कर्मवाच्ये विधिलिङ्गलकारः। छात्रेण पुस्तकं पठनीयम्, अत्र कर्मवाच्ये तव्यत् प्रत्ययस्य कृदन्तं योजितम्। एवं विधिलिङ्गलकारस्यापि तालिका भवितुम् अर्हति। कर्मवाच्ये विधिलिङ्गलकारः। रामेण ग्रन्थः पठ्येत, रामेण ग्रन्थौ पठ्येयाताम्, रामेण ग्रन्थाः पठ्येरन्। पुनः पुस्तकम् उद्दिश्य अहं वदामि, देवेन त्वं पठ्येथाः, देवेन युवां पठ्येयाथाम्, देवेन यूयं पठ्येध्वम्। उत्तमपुरुषे पुस्तकं स्वयं स्वस्य विषये वदति, देवेन अहं पठ्येय, देवेन आवां पठ्येवहि, देवेन वयं पठ्येमहि। पुनः आत्मनेपदी धातोः अपि कर्मवाच्यं विधिलिङ्गलकारे भवितुम् अर्हति। रामेण भवान् वन्द्येत, रामेण भवन्तौ वन्द्येयाताम्, रामेण भवन्तः वन्द्येरन्। पुनः पार्वती अस्ति, सा ईश्वरं वदति, देवेन त्वं वन्द्येथाः, देवेन युवां वन्द्येयाथाम्, देवेन यूयं वन्द्येध्वम्। एवं पुनः ईश्वरः स्वस्य विषये वदति, देवेन अहं वन्द्येय इति एकं। यदि द्विवचने तथा बहुवचने, देवेन आवां वन्द्येमहि, देवेन वयं वन्द्येमहि। एवं वाक्यानि भवितुम् अर्हन्ति। इदानीं कर्मवाच्यस्य एकत्रिततालिका भवितुम् अर्हति। यत्र कर्मवाच्यं लट्लकारः, कर्मवाच्यं लङ्लकारः, कर्मवाच्यं लोट्लकारः, कर्मवाच्यं विधिलिङ्गलकारः, पुनः लृट्लकारः अपि भवितुम् अर्हन्ति। एवं वयं कर्मवाच्यस्य तालिकां
एकत्रिततालिकाम् अपि कर्तुं शक्नुमः। अत्र प्रथमपुरुषस्य वाक्यानि सन्ति, पुनः एवं मध्यमपुरुषस्य वाक्यानि अपि एकत्र, सर्वे लकाराः एकत्र, पुनः उत्तमपुरुषस्य अपि वाक्यानि यत्र सर्वे लकाराः एकत्र, पुनः एवं एतानि क्रियापदानि परस्मैपदी क्रियापदानि, किन्तु पुनः एवमेव तालिका आत्मनेपदी क्रियापदानाम् अपि भवितुम् अर्हति। परिचय पुस्तके एकः महत्वपूर्णः विभागः सन्धिः इति। स्वरसन्धिः इति विभागस्य परिचयः अस्मिन् पुस्तके अस्ति। अत्र सन्धिः इत्युक्ते किम् इति प्रथमपाठे दर्शितम् अस्ति, यत्र पदस्य अतिशयितः सन्निधिः, सः सन्धिः। तत्र यदा सन्धिः भवति तदा किं किं परिवर्तनं भवति? आदेशः भवति, आगमः भवति, लोपः भवति, प्रकृतिभावः वा भवति। सन्धिः इत्यस्य प्रकारत्रयं: स्वरसन्धिः, व्यञ्जनसन्धिः, विसर्गसन्धिः इति अत्र दर्शितम्। अस्मिन् परिचयपुस्तके सन्धिः इति स्वरसन्धीनां 6 प्रकाराः दर्शिताः सन्ति। सवर्णदीर्घसन्धिः, गुणसन्धिः, वृद्धिसन्धिः, यण् सन्धिः, यान्तवान्तादेशसन्धिः, पूर्वरूपसन्धिः। अत्र सवर्णदीर्घसन्धिः इति नियमाः दर्शिताः सन्ति। द्वितीयपाठे उदाहरणानि सन्ति। पुनः तृतीयपाठे गुणसन्धिः इति नियमाः दर्शिताः सन्ति, उदाहरणानि च सन्ति। वृद्धिसन्धिः चतुर्थपाठे, उदाहरणानि च। पंचमपाठे यणसन्धिः, उदाहरणानि च। षष्ठे पाठे पूर्वरूपसन्धिः, नियमः, उदाहरणानि च। सप्तमे पाठे यान्तवान्तादेशसन्धिः। अत्र नाम किञ्चित् भिन्नम् अस्ति। यान्त इति य अन्त, यस्य अन्ते य अस्ति सः शब्दः, सः प्रत्ययः। य अन्त, यान्त, वान्त, व अन्त, व इति यस्य प्रत्ययस्य अन्ते अस्ति, वान्त इत्येतेषाम् आदेशः यान्त वान्त आदेश, यान्त वान्तादेश सन्धिः। तत्र नियमाः सन्ति, उदाहरणानि सन्ति। पुनः प्रकृतिभावः इति अष्टमे पाठे, यत्र गुणसन्धिः, यण्सन्धिः, सवर्णदीर्घसन्धिः वा शक्यते, किन्तु विकल्पेन कदाचित् सन्धिः कृतः नास्ति, सः अस्ति प्रकृतिभावः। सन्धिः अपि भवति अथवा विकल्पेन प्रकृतिभावः अपि भवति। तथैव यान्तवान्तादेशसन्धिः कदाचित् भवति, विकल्पेन यकार वकार लोपः अपि भवति इति अष्टमपाठे दर्शितम् अस्ति। एते 6 प्रकाराः अस्मिन् परिचयपुस्तके दर्शिताः सन्ति।